वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अस्मि। अद्य लघुमञ्जूषायां धात्वर्ध निरूपणे चतुर्थः पाठ्यांशः मया अध्याप्यते। अयं पाठ्यांशः सर्वकारकाणां धात्वर्धे इति वाक्यादारभ्य आकांक्षोत्थापनादित्याहुः इति वाक्यपर्यन्तम् अयं पाठ्यांशः वर्तते। इदानीम् अस्य पाठस्य मुख्याः अंशाः मया विव्रियन्ते। सर्वकारकाणां धात्वर्धे अन्वयः। सकलकारकान्वितः धात्वर्ध एव क्रिया इत्यभिधीयते। यावत् सिद्धमसिद्धं वा साध्यत्वेनाभिधीयते, आश्रित क्रमरूपत्वात् सा क्रियेत्यभिधीयते। गुणभूतैरवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिताभेदः क्रियेति व्यपदिश्यते। अत्र द्वे हरिकारिके प्रदर्शिते वर्तेते। अनयोः द्वितीयकारिका क्रिया स्वरूपबोधिका, प्रथमकारिका तद्गत धर्मबोधिका। नाम प्रथमकारिका क्रिया लक्षणमिति वक्तव्यं, द्वितीयकारिका क्रिया धर्मपरमिति वक्तव्यम्। एवं व्यापारसमुदायस्य किमपि कारणं न भवेत् इति आशंका, तस्याः समाधानञ्च अस्मिन् पाठ्यांशे उच्यते। अवयवद्वारकं समुदायस्य उत्पाद्यत्वम् इति। व्यापारसमुदायस्य क्रियात्वे अधिश्रयणकाले स्थालीपचति इति प्रयोगः न स्यात्। इत्युक्तौ एकैकावयवेपि समूहरूपारोपात् न दोषः इति समाधानम् उच्यते। आरोपे च प्रतीतिरेव मूलम्। इदानीं धात्वर्थस्य गौणत्वापत्तिः शङ्किता, तस्याः शङ्कायाः वारणञ्च अस्मिन् पाठ्यांशे उच्यते। एवं जातिपक्षमाश्रित्य समाधानान्तरमपि अस्मिन् पाठ्यांशे उच्यते। तण्डुलादिकर्मणः विक्लित्यादिफले अन्वयः यथा भवति तथा उच्यते। फलस्यापि स्वजनकव्यापारगतपौर्वापर्यारोपेण क्रियात्वेनैव भानम् इत्यपि प्रतिपाद्यते। एवं साध्यत्वं नाम किम् इत्यपि अस्मिन् पाठ्यांशे प्रतिपाद्यते। हिरुगाद्यव्ययानां क्रियाप्रधानत्वव्यवहारः कथं वा भवति? पत्यादिस्थले भवति क्रियाप्रधानत्वव्यवहारः पत्यादीनां, हिरुगाद्यव्ययानां कथं भवति इत्युक्तौ क्रियामात्रविशेषणत्वादेव अयं व्यवहारः भवति इति समाधानमप्युच्यते। अनन्तरं कृष्णं न मेच्चेत् सुखं यायात् इत्यादौ कथं वा अन्वयः भवति इत्यपि अस्मिन् पाठ्यांशे निरूप्यते। इदानीम् अस्य पाठ्यस्य उपोद्घातः संग्रहेण मया उच्यते भवतां सौकर्याय। सर्वकारकाणां धात्वर्धे एव अन्वयः इति सिद्धान्तः। सकलकारकान्वितः धात्वर्ध एव क्रिया इति अभिधीयते। अत्र द्वे हरिकारिके वर्तेते।
యావత్ సిద్ధమసిద్ధం వా సాధ్యత్వేనాభిధీయతే ఆశ్రిత క్రమరూపత్వాత్ సాక్రియేత్యభిధీయతే ఇది ఏకాకారికా ఇయం కారికా క్రియాయాః లక్షణం బోధయతి ఇది భవద్భిః జ్ఞాతవ్యం. గుణభూతైరవయవైః సమూహః క్రమజన్మనాం బుద్ధ్యా ప్రకల్పితాభేదః క్రియేతి వ్యపదిశ్యతే ఇది ద్వితీయకారిక. అనయా కారికయా క్రియాయాః స్వరూపముచ్యతే ఇతి ఇత్యపి భవద్భిః జ్ఞాతవ్యం. ఏవం అస్మిన్ పాఠ్యాంశే తత్తదవయవానాం వ్యాపారాణాం కారణం వర్తతే కిల వ్యాపార సముదాయస్య కిం కారణం వర్తతే ఇతి ప్రశ్నః అవయవద్వారకం సముదాయస్య ఉత్పాద్యత్వం వర్తతే ఇది సమాధానం అస్మిన్ పాఠ్యాంశే మయా ఉచ్యతే. వ్యాపార సముదాయస్య యది క్రియాత్వం అంగీక్రియతే తర్హి అధిశ్రయణకాలే స్థాళీపచతి ఇతి ప్రయోగ అనాపత్తిః దోషః. తత్ర కేవలం ఏకः వ్యాపారः అధిశ్రయణాత్మకः వర్తతే, వ్యాపార సముదాయः నాస్తి. इति चेत् एकैकावयवेपि समूह रूप आरोपात् न दोषः इति. समुदायत्वस्य आरोपः व्यापार समुदायत्वम् आरोप्यते एकैकस्मिन् व्यापारे. आरोपे च किं प्रमाणम् इत्युक्तौ अधिश्रयणकाले स्थालीपचति इति प्रयोग एव प्रमाणम्. धात्वर्थस्य गौणत्वं स्यात् इति चेत् तस्याः शङ्कायाः वारणमपि उच्यते. अनन्तरं जातिपक्षमाश्रित्य समाधानान्तरम् उच्यते. अनन्तरं तण्डुलादिकर्मणः विक्लित्यादिफले अन्वयप्रकारः उच्यते. फलस्यापि क्रियात्वेनैव भानमित्यपि निरूप्यते. यतः स्वजनकव्यापारगतपौर्वापर्यं फले आरोप्यते, अतः फलस्यापि क्रियात्वेनैव भानमित्यपि निरूप्यते. साध्यत्वं किं रूपमित्यपि अस्मिन् पाठ्यांशे निरूप्यते. एवं हिरुगाद्यव्ययानां क्रियाप्रधानत्वव्यवहारः क्रियामात्रविशेषणत्वादेव इत्यपि निरूप्यते. कृष्णं न मेच्छेत् सुखं यायादित्यादौ कथम् अन्वयप्रकारः इत्यपि अस्मिन् पाठ्यांशे मया निरूप्यते. सर्वकारकाणां धात्वर्धे एव अन्वयः इति सिद्धान्तः. कर्तृकारकं वा भवतु कर्मकारकं वा भवतु यत् किमपि भवतु धात्वर्धे व्यापारे एव तेषां कारकाणाम् अन्वयः. कर्मकारकस्यापि धात्वर्धे व्यापारे अन्वयः, क्रियायाम् अन्वयः इति प्रतिपाद्यते. अयमेव सर्वकारकान्वित धात्वर्ध एव क्रिया इत्यभिधीयते. अत्र हरिकारिकाद्वयं ग्रन्थे प्रदर्शितं वर्तते. यावत् सिद्धमसिद्धं वा साध्यत्वेनाभिधीयते आश्रित क्रमरूपत्वात् साक्रियेत्यभिधीयते इति प्रथमकारिका. संक्षेपेण मया उच्यते. यावत् सर्वं सिद्धं वा भवतु असिद्धं वा भवतु यदि साध्यत्वेन विवक्ष्यते अभिधीयते तर्हि आश्रित क्रमरूपत्वात् नाम क्रमरूपं पौर्वापर्यम् आश्रित्य तत्सर्वं क्रिया इति अभिधीयते. नाम साध्यत्वेन विवक्षितः सर्वोऽप्यर्थः क्रिया इत्यभिधीयते. घटः यद्यपि सिद्धः परन्तु घटः क्रियते इत्यादावपि क्रियाद्वारैव घटस्य साध्यत्वम्. क्रियते इति पदयोजनेनैव स्वतः घटादिषु साध्यत्वं
गमयति। क्रियते इति क्रिया इति क्रियाशब्दस्य व्युत्पत्तिः। तदेव क्रियावाचकत्वम् अस्त्यादावपि साधयिष्यति इति अनुपदमेव मया निरूप्यते। यावत् सिद्धमसिद्धं वा साध्यत्वेनाभिधीयते आश्रित क्रमरूपत्वात् साक्रियेत्यभिधीयते। गुणभूतैरवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिताभेदः क्रियेति व्यपदिश्यते इति हरिकारिकाद्वयं वर्तते। अत्र द्वितीयया कारिकया क्रियास्वरूपं बोधितं, प्रथमकारिकया क्रियालक्षणं बोधितम्। अत्र क्रियास्वरूपबोधिका द्वितीयकारिका प्रथमतः मया विव्रियते। गुणभूतैरवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिताभेदः क्रियेति व्यपदिश्यते। पश्यन्तु, क्रमजन्मनां, क्रमेण उत्पत्तिमतां, जन्म नाम उत्पत्तिः अर्थः। के ते उत्पत्तिमन्तः व्यापारा एव। कथमुत्पद्यन्ते? कारकेभ्यः, चैत्रादि कारकेभ्यः। कारकेभ्यः क्रमेण उत्पत्तिमतां व्यापाराणां यः समूहः वर्तते, समूहः प्रधानः, समूहं प्रति अप्रधानीभूताः अवयवाः। तदेव उक्तं क्रमजन्मनाम् इति पदस्य एतावत्पर्यन्तं योजनं कर्तव्यं। क्रमजन्मनां व्यापाराणां समूहं प्रति एतावत्पर्यन्तं योजनं कृत्वा योजयित्वा इदानीं गुणभूतैः अवयवैः तादृशसमूहं प्रति अप्रधानीभूतैः तत्तद्रूपेण भासमानैश्च हूत्कारत्वेन रूपेण, अधिश्रयणत्वेन रूपेण, एतादृश तत्तद्रूपेण भासमानैश्च अवयवैः युक्तः यः समूहः सः समूह एव क्रिया इति व्यपदिश्यते। कीदृशः सः समूहः? बुद्ध्या प्रकल्पिताभेदः। संकलनात्मिकया एकत्वबुद्ध्या प्रकल्पिताभेदः समूहः क्रियेति व्यपदिश्यते। एतासां तत्तत्क्रियाणां यत् बुद्धौ संकलनं वर्तते, तादृश संकलनात्मिकया एकत्वबुद्ध्या एतादृश तत्तत्क्रियाणां प्रकल्पितः यः अभेदः नाम भिन्न भिन्न रूपेण प्रतीत्यभावः, तादृश प्रकल्पिताभेदः समूह एव क्रिया इति व्यपदिश्यते इति द्वितीयकारिकया क्रिया स्वरूपम् उपदिष्टं वर्तते। पचति इत्यादौ कः समुदायात्मकः व्यापारः इति पश्यामः। तत्र अधिश्रयणात् आरभ्य अधश्रयणपर्यन्तं पात्रस्य अधिश्रयणं, पाकः आरब्धः, पात्रस्य अधश्रयणं, पाकः समाप्तः। तत्र अधिश्रयणात् आरभ्य अधश्रयणपर्यन्तं नाम अधिश्रयणाद्यधश्रयणान्तसमुदायमादाय पचति इति प्रयुज्यते। तादृश अधिश्रयणाद्यधश्रयणान्तसमुदायं प्रति अधिश्रयणादयः गुणभूताः अप्रधानीभूताः।
తేషామేవ అధిశ్రయణాదీనాం సమూహరూపతయా వివక్షాయాం తద్వాచినాం పచాదీనాం తాదృశ సమూహవాచినాం పచాదీనాం ధాతు సంజ్ఞా భవతి. క్రమేణ ఉత్పన్నానాం తేషాం సంకలనాబుద్ధ్యా ఏకత్ర అవస్థానాత్ ఏకత్ర బుద్ధౌ అవస్థానాత్ సమూహ సమూహి వ్యవహారః. సమూహ సమూహి వ్యవహారः కథం వా ఘటతే ఇతి ఏకः ప్రశ్నः అస్తి. అవయవాः క్రమేణ ఉత్పద్యంతే, తే ఏకదా అదృష్టాः. కథం సమూహ సమూహి వ్యవహారः ఇత్యుక్తౌ తత్ర సమూహ సమూహి వ్యవహారः ఏవం వక్తవ్యः భవతి. తేషాం సంకలనాబుద్ధ్యా ఏకత్ర అవస్థానాత్ హేతోః సమూహ సమూహి వ్యవహారः అత్ర వక్తవ్యः భవతి. బుద్ధేరేకత్వం నామ ఏకఫల విషయత్వం ఇత్యర్థః. తత్ర అవయవాశ్రయం పౌర్వాపర్యం వక్తవ్యం సముదాయాశ్రయం ఏకత్వం వక్తవ్యం ఇత్యపి అత్ర వివరణం గ్రంథే దృశ్యతే. యావత్ సిద్ధమసిద్ధం వా సాధ్యత్వేనాభిధీయతే ఆశ్రిత క్రమరూపత్వాత్ సా క్రియేత్యభిధీయతే ఇతి ప్రథమకారికా వర్తతే కిల. క్రియాలక్షణ బోధికా ఇయం కారికా. క్రియతే ఇతి క్రియా ఇతి క్రియాశబ్దస్య వ్యుత్పత్తిః. ఆశ్రిత క్రమరూపత్వాత్ ఇతి క్రియాశబ్దస్య అర్థః వర్ణ్యతే. ఆశ్రిత క్రమరూపత్వాత్ సా క్రియేత్యభిధీయతే ఇతి. తత్తత్కారకైః క్రమేణ అవయవానాం ఉత్పత్త్యా క్రియమాణా ఇత్యర్థః. పచతి పక్ష్యతి ఇత్యాదౌ అసిద్ధం అనిష్పన్నం అపాక్షీతిత్యాదౌ సిద్ధం. సిద్ధం అసిద్ధం వా సాధ్యత్వేన అభిధీయమానా ఆశ్రిత క్రమరూప అవయవానాం క్రమేణ ఉత్పత్త్యా ఆశ్రిత క్రమరూపా క్రియా ఇత్యభిధీయతే. సూత్ర పుత్ర ఘటాదిరూప నామార్థస్యాపి సాధ్యత్వేన వివక్షాయాం క్రియాత్వం వర్తతే ఏవ. అతః కారికాయాం కిముక్తం? యావత్ సిద్ధమసిద్ధం వా నిష్పన్నం వా భవతు అనిష్పన్నం వా భవతు సాధ్యత్వేన అభిధీయతే చేత్ క్రమరూపం పౌర్వాపర్యం ఆశ్రిత్య సా క్రియేత్యభిధీయతే ఇతి అస్యాః కారికాయాः అర్థः. ఇదానీం క్రమేణ తత్తద్వ్యాపారాः అవయవభూతాः ఉత్పద్యంతే ఇత్యుక్తం కిల. అతః తత్తదవయవభూతానాం ఫూత్కారాది వ్యాపారాణాం కేనచిత్ కారణేన ఉత్పత్తిః వక్తవ్యా కిల. అతః తేనైవ కేనచిత్ కారణేన అవయవానాం తత్తదవయవానాం ఉత్పత్తౌ పునః వ్యాపార సముదాయః క్రియా ఇతి యదుక్తం తస్యాః క్రియాయాः కిమపి కారణం న స్యాత్. అవయవానాం కారణేనైవ సంభవే వ్యాపార సముదాయస్య కారణాసంభవः. అతః వ్యాపార సముదాయస్య
उत्पत्तिः कथं केन कारणेन इत्युक्तौ अत्र समाधानम् एवं वर्तते। समुदायस्य उत्पाद्यत्वम् अवयवद्वारा, अवयवानाम् उत्पत्तेः तत्तद्धेतोः उत्पत्तेः समुदायस्यापि उत्पाद्यत्वम् अभिमतं वर्तते। अत एव क्रियाणां क्रमेण उत्पत्त्या इत्युक्तम्। क्रिया अवयवानां क्रमेण उत्पत्त्या इति क्रियते इति क्रिया इत्यस्य हेतुकथनम् इत्यपि मन्तव्यम्। इदानीं किम् अस्माभिः ज्ञातम् इत्युक्तौ व्यापारसमुदायः क्रिया इति ज्ञातम्। तर्हि यदि व्यापारसमुदायः क्रिया चेत् अधिश्रयणाद्येकैकव्यापारस्य क्रियात्वं न स्यात्। व्यापारसमुदायः क्रिया किल, एकैकः व्यापारः क्रिया न भवति। तर्हि अधिश्रयणस्य क्रियात्वाभावे व्यापारत्वाभावे अधिश्रयणकाले स्थालीपचति इति प्रयोगानापत्तिः दोषः इत्युक्तौ इदं समाधानमुच्यते। एकैकावयवेपि समूहरूपारोपात् व्यापारसमुदायत्वम् आरोप्यते एकैकस्मिन् अवयवे। अतः एकैकस्मिन् व्यापारे व्यापारसमुदायारोपात् अधिश्रयणकालेपि पचति इति व्यवहारः घटते। व्यापारसमुदायः तस्मिन् काले मास्तु, तथापि एकमेव अधिश्रयणं वर्तताम्, तथापि तस्मिन् अधिश्रयणे व्यापारसमुदाय आरोपात् पचति इति व्यवहारः घटते एव। तर्हि एकैकस्मिन् व्यापारे व्यापारसमुदायारोपे किं प्रमाणम् इत्युक्तौ अधिश्रयणकाले पचति इति प्रतीतिरेव प्रमाणम्। अधिश्रयणारम्भे एव फलाभिसन्धेः समस्तक्रियाकलापः तत्रैव अध्यस्यते। नाम अधिश्रयणारम्भे एव अथवा अधिश्रयणाद्येकैकावयवे एव अध्यस्यते। यतः फलस्य अभिसन्धिः तस्मिन् काले वर्तते, अधिश्रयणारम्भे वर्तते। अतः समस्तक्रियाकलापः एकैकस्मिन् व्यापारे अधिश्रयणादौ आरोप्यते, नाम अध्यस्यते। अतः अधिश्रयणारम्भेपि स्थालीपचति इति प्रयोगस्य उपपत्तिः भवति। अधिश्रयणादौ एकैकस्मिन् अवयवे व्यापारसमुदायस्य आरोपः उक्तः किल, तथा च अधिश्रयणादेः आरोपितक्रियात्वं वर्तते, स्वाभाविकं क्रियात्वं नास्ति। अतः तादृश अधिश्रयणादिकर्तरि लकारः कथं वा भवेत् इत्युक्तौ इदं समाधानं ग्रन्थे उक्तम्। अध्यासगृहीतयैव क्रियया आख्यातस्य सम्बन्धग्रहो वाच्यः। अध्यासगृहीता या क्रिया तादृशक्रियया आख्यातस्य लकारस्य तिङः सम्बन्धग्रहः वाच्यः इति। अत्र अयमर्थः अस्य वाक्यस्य अध्यासगृहीतया नाम बुद्ध्या विषयीकृतया क्रियया आख्यातस्य धातोः सम्बन्धः। अतः अध्यस्तक्रियासमुदाये धातोः शक्तिरिति सिद्धम्। ननु तदानीं धात्वर्थस्य गौणत्वापत्तिः। तत्र समुदायस्य आरोपः, एकैकस्मिन् व्यापारे समुदायस्य आरोपः, तर्हि धात्वर्थः गौणः स्यात् इत्युक्तौ अयि भोः कुत्र गौणत्वव्यवहारः? यत्र
गौणत्वेन व्यवहारः भवद्भिः क्रियते तदपेक्षया कश्चन मुख्यः अर्थः स्यात् चेत् गौणत्वव्यवहारः कर्तुं शक्यते। गौर्वाहिकः इत्यत्र तस्मिन् पुरुषे गोगत जाट्यादिधर्मः कस्मिंश्चित् पुरुषे वाहिके गोगत जाट्यादिधर्मः आरोप्यते। तत्र प्रधानः मुख्यः मुख्यार्थबोधकः गोशब्दः वर्तते। गौणः गौणार्थबोधकः वाहिकः इति वर्तते। प्रकृते गौणस्य तत्तद्व्यापारस्य अपेक्षया अतिरिक्तः मुख्यार्थः नास्ति। अतः तस्य गौणत्वं नैव वक्तुं शक्यते। अतः अध्यस्तस्य सर्वदा गौणत्वं सर्वदा अमुख्यत्वमेव इति अभिप्रायः। अधिश्रयणकालेपि पचतीति प्रयोगोपपत्तये जातिपक्षः आश्रियते। जातिपक्षमाश्रित्य समाधानान्तरमुच्यते। यद्वा तादृश अनेक व्यक्तिवृत्ति जातिरेव क्रिया। फूत्कारादि तत्तद्व्यापार व्यक्तयः याः सन्ति तत्र वर्तमाना या जातिः क्रियात्वं तादृश जातिरेव क्रिया इति अस्माभिः उच्यते। भोः यदि जातिरेव क्रिया स्यात् तर्हि जातेः नित्यत्वात् तस्याः साध्यत्वेन व्यवहारः कथं वा भवेत् इत्युक्तौ व्यक्तिद्वारकञ्च तस्याः साध्यत्वं जातेः साध्यत्वं। व्यक्तीनां साध्यत्वं वर्तते इति कृत्वा जातेरपि साध्यत्वव्यवहारः इति अस्माभिः मन्तव्यम्। कथं क्रियात्वजातिः कथं वा स्वीकर्तुं शक्यते इत्युक्तौ किञ्चित् उपपादनं मया क्रियते। घटत्वजातिः वर्तते। कथं घटोऽयं घटोऽयं घटोऽयम् इति रीत्या अनुगतप्रतीतिः अयं घटः अयं घटः अयं घटः इति रीत्या अनुगतप्रतीतिः वर्तते। तादृश अनुगतप्रतीतिसद्भावात् घटत्वजातिसिद्धिः। एवं कर्तृकर्मादिभेदेपि चैत्रः पचति तण्डुलं पचति इति तण्डुलं पचति एवं रीत्या कर्तृकर्मादिभेदेपि पचति इति एकाकारा प्रतीतिः दृश्यते। तादृश पचति इति एकाकारा प्रतीतिरेव क्रियागत क्रियात्वजातौ प्रमाणम्। तादृश क्रियात्वजातिरेव धातुवात्या। अय्योः जातिः नित्या कथं तस्याः साध्यत्वम् इत्युक्तौ इदानीमेव मया उक्तं व्यक्तिद्वारा तस्याः साध्यत्वं घटते। कथम् इत्युक्तौ जातिव्यञ्जकानां क्रियात्वजातिव्यञ्जकानाम् अवयवक्रियाणां क्रियात्वजातिव्यञ्जिकानाम् अवयवक्रियाणां युगपद असन्निधानात् कथं जातेः अभिव्यक्तिः इति प्रश्नः उदयात्। अवयवक्रियाणां युगपत् सन्निधानं नास्ति। तत्तत्तत्तद्घटानां युगपत् सान्निध्यं वर्तते। तत्र घटत्वजातेः अभिव्यक्तिः घटते। अत्र एकक्रिया समाप्त्यनन्तरम् अन्या क्रिया आरभ्यते।
अवयवक्रियाः सर्वाः युगपत् न सन्निहिताः। अतः अवयवक्रियाणां युगपत् असन्निधानात् कथं क्रियात्वजातेः अभिव्यक्तिः इति प्रश्नः। इदं समाधानं स्फोटवत् अस्याः क्रमवद्भिरपि क्रियाक्षणैः अभिव्यक्तिः उपपद्यते इति। यथा स्फोटस्य क्रमिकवर्णैः अभिव्यक्तिः, एकवर्णोच्चारणानन्तरं द्वितीयवर्णोच्चारणकाले प्रथमवर्णः नष्टः। अतः यथा स्फोटस्य क्रमिकवर्णैः अभिव्यक्तिः तद्वत् क्रमिकव्यापारैः क्रियात्वजातेरपि अभिव्यक्तिः अस्माभिः उच्यते। क्रमिकवर्णैः अभिव्यक्तः स्फोटः यथा तत्तदर्थबोधकः, एवमेव क्रियात्वजात्या तत्तद्व्यापाराणां बोधः व्यापारसमुदायस्य वा बोधः भवत्येव। अत्र अयं प्रश्नः वर्तते, किमुक्तं सर्वकारकाणां धात्वर्थे एव अन्वयः इत्युक्तं। तण्डुलस्य कर्मणः विक्लित्यादि फले अन्वयः वर्तते किल। इदं फलं विक्लित्तिः साध्यत्वेन तस्याः अभानात् क्रियात्वाभावात् सर्वकारकाणां धात्वर्थे अन्वयः इति कथं वा वक्तुं शक्यते। सर्वकारकाणां धात्वर्थे अन्वयः, सर्वकारकान्वित धात्वर्थ एव क्रिया इति कथं वा भवद्भिः वक्तुं शक्यते। कर्मकारकस्य धात्वर्थे अन्वयः, क्रियायाम् अन्वयः नास्ति किल इत्युक्तौ इदं समाधानम् अयिभोः फलस्यापि क्रियात्वेन एव भानम् अङ्गीक्रियते। कथं स्वजनक व्यापारगत पौर्वापर्यारोपेण। फलजनकः यः व्यापारः फूत्कारादि व्यापारः तद्गतं यत् पौर्वापर्यं व्यापारगतं यत् पौर्वापर्यं पूर्वापरीभावः सः फलेपि आरोप्यते। अतः अस्यापि फलस्य व्यापारत्वेन भानं क्रियात्वेन एव भानं घटते। फलस्यापि साध्यत्वेन भानं क्रियात्वेन भानं क्रियात्वम् अङ्गीक्रियते। अत एव कर्मकर्तरि प्रयोगे तण्डुलः पच्यते स्वयमेव इत्युक्तौ धातोः फलमेव अर्थः। तत्र कर्तृगतव्यापारः अविवक्षितः, कर्मगतव्यापार एव विवक्षितः फलं। धातुना केवलं फलमभिधीयते। भूवादयो धातवः इति सूत्रेण क्रियावाचकानां धातुसंज्ञा विहिता। इदानीम् अस्मिन् कर्मकर्तृप्रयोगे क्रियावाचकत्वं नास्ति, कथं वा धातुत्वम् इति प्रश्नः स्यात्। समाधानमिदं फलस्यापि क्रियात्वेनैव भानम्। अतः क्रियावाचकत्वेन फलमात्रवाचकस्य पत्यादेः क्रियावाचकत्वेन धातुत्वसिद्धिः भवत्येव। इदानीं साध्यत्वं किं स्वरूपमिति विव्रियते। प्रथमतः सिद्धत्वं किमिति मया उच्यते। क्रियान्तराकांक्षोत्थापकतावच्छेदकं यद्वैजात्यं तद्रूपम् इति। क्रियान्तराकांक्षायाः उत्थापकतावच्छेदकं यद्वैजात्यं तद्रूपमेव सिद्धत्वं। पश्यन्तु, पाकः इति वर्तते। पाकः इत्युक्तौ अन्यक्रियायाः आकांक्षा भवति। भवति वा, भविष्यति वा, अभूत् वा। अतः पाकः इत्यत्र
तत्र भासमानक्रियायाः सिद्धत्वं यतः क्रियान्तराकाङ्क्षायाः उत्थापकतावच्छेदकं वैजात्यं सिद्धत्वं तत्र वर्तते। साध्यत्वं नाम किं? पूर्वापरीभूत अवयवत्व समानाधिकरणं कारकान्वय योग्यतावच्छेदकं क्रियांतराकांक्षा अनुत्थापकतावच्छेदकं यद्वैजात्यं तद्रूपं। दलत्रयं वर्तते, विवरणं करोमि। पूर्वापरीभूताः ये अवयवाः तादृश अवयवत्व समानाधिकरणं नाम अवयवत्वाधिकरण वृत्ति एवं कारकान्वय योग्यतावच्छेदकम् एवं क्रियांतराकांक्षा अनुत्थापकतावच्छेदकं यद्वैजात्यं वर्तते तदेव साध्यत्वम्। पश्यन्तु, चैत्रस्तण्डुलं पचति इत्यत्र तत्र क्रिया साध्यत्वेन रूपेण भासते। कथं साध्यत्वं तस्यां क्रियायां वर्तते इत्युक्तौ तत्र पूर्वापरीभूताः अवयवाः इत्युक्तौ अधिश्रयणादयः व्यापाराः। तादृश अवयवत्वाधिकरणवृत्ति साध्यत्वं भवति। एवम् अथवा अत्र पचिधातुपात्तक्रिया भवति। पचिधातुपात्तक्रिया इत्युक्तौ क्रियात्वम् इति वक्तव्यं। यतः अवयवत्वाधिकरणे अवयवे वर्तमानम् इत्युक्तौ क्रियात्वं। तत्र पचति इत्युक्तौ भवति वा भविष्यति वा अभूत् वा इति आकाङ्क्षा नास्ति, किन्तु कः पचति इति आकाङ्क्षा अस्ति। अतः कारकान्वय योग्यतावच्छेदकं तादृशं क्रियात्वं। पचति इत्युक्तौ चैत्रः पचति इति कारकस्य अन्वय योग्यता तस्यां क्रियायां वर्तते। कारकान्वय योग्यतावच्छेदकं पचिधातुपात्तक्रियात्वं भवति। एवं क्रियांतराकाङ्क्षा अनुत्थापकतावच्छेदकं अन्यक्रियायाः आकाङ्क्षा नास्ति, अन्यक्रियायाः आकाङ्क्षायाः उत्थापकतावच्छेदकम् ईदृशं पचिधातुपात्तक्रियात्वं नैव भवति। अतः पूर्वापरीभूत अवयवत्व समानाधिकरणं कारकान्वय योग्यतावच्छेदकं क्रियांतराकाङ्क्षा अनुत्थापकतावच्छेदकं यद्वैजात्यं तदेव साध्यत्वं। तच्च साध्यत्वं पचति इत्यादौ पचिधातुपात्त क्रियायां वर्तते इति कृत्वा तत्र क्रियायाः साध्यत्वेन भानम्। एवञ्च अन्ततः पाकः इत्यादौ क्रियायाः सिद्धत्वेन भानं। सा क्रिया सत्वभूता। पचति इत्यादौ क्रियायाः साध्यत्वेन भानं। सा क्रिया असत्वभूता। अत्र अयं प्रश्नः उदेति, पचत्यादि शब्दोपात्तानामेव क्रियात्वं न्याय्यं, तस्याः क्रियायाः साध्यत्वेन भानं न्याय्यम्। अतः पचत्यादीनां क्रियाप्रधानत्वव्यवहारः अंगीक्रियते। हिरुगाद्यव्ययानां क्रियाप्रधानत्वव्यवहारः कथं वा उपपद्यते इति प्रश्नः। अयोः क्रियामात्र विशेषणत्वादेव तेषाम् अव्ययानां क्रियाप्रधानत्वव्यवहारः इति समाधानम्। तेषां केवलं क्रियायामेव विशेषणं भुक्त्वा व्रजति इति वर्तते। भुक्त्वा इति क्त्वान्तप्रयोगः अस्ति। तत्र तदर्थस्य केवलं व्रजत्यादि धातुपात्तक्रियायाम् अन्वयः। तथैव हिरुगाद्यव्ययानामपि केवलक्रियायां विशेषणत्वं नान्यत्र। अत एव तेषां क्रियाप्रधानत्वव्यवहारः। अन्येषां केषाञ्चित् अव्ययानां क्रियाप्रधानत्वं नास्ति। स्वः प्रतिरित्यादौ स्वरादीनां नामार्थेपि अन्वयः वर्तते। स्वरादीनाम्
अतः तेषां क्रियाप्रधानत्वव्यवहारः नास्ति। पाकः इत्यादौ यद्यपि प्रकृत्या असत्वभूता भावना अभिधीयते, घया सत्वभूता भावना अभिधीयते, तथापि घैवात्य सिद्धभावनायाः प्रधानत्वेन तत्र क्रियायाः सिद्धत्वेन एव व्यवहारः इति अस्माभिः मन्तव्यं। सर्वत्र धातुः साध्यीभूत क्रियामेव अभिधत्ते, तथापि पचति इत्यादावेव भावनायाः साध्यत्वेन व्यवहारः, पाकः इत्यादौ भावनायाः सिद्धत्वेन व्यवहारः। एतावत्पर्यन्तं किमुक्तं? धातुतः क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपेण क्रियायाः भानमित्युक्तं, क्रियायाः उपस्थितिः इत्युक्तम्। अयि भोः, कृष्णं न मेच्चेत् सुखं यायात् इति प्रयोगः। अत्र नमेत् इति प्रयोगः तिङन्तप्रयोगः। नमधातुना तादृश साध्यत्वविशिष्ट क्रियायाः उपस्थितिः स्वीकर्तव्या। नाम किमागतं? क्रियान्तराकांक्षा नास्ति इत्यागतम्। साध्यत्वेन भानमित्युक्तौ क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपेण क्रियायाः भानमिति किल अर्थः। एवञ्च नमेत् क्रियायाः यायात् क्रियायाश्च परस्परमन्वयः कथं वा भवति? कृष्ण नमस्कार हेतुका सुखप्राप्तिः इति शाब्दबोधः कथं वा भवितुमर्हति इति प्रश्नः अस्ति। इदं समाधानं चेत् शब्द समभिव्याहारेण आकांक्षायाः उत्थितिः भवति इति। चेत् शब्द एव आकांक्षां जनयति। अतः नमेत् क्रियायाः यायात् क्रियायाश्च, नाम नमधातूपास्त क्रियायाः याधातूपात्त क्रियायाश्च परस्परम् अन्वयः भवत्येव। अतः साध्यत्वलक्षणे नाम क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वम् इति साध्यत्वलक्षणे पदान्तर समभिव्याहाराभावे सति इति विशेषणं देयम्। अत्र पदान्तर समभिव्याहारः अस्ति। चेत् शब्दः अस्ति। वस्तुतः अत्र समभिव्याहार कारणादेव अत्र अनयोः क्रिययोः आकांक्षया अन्वयः इति। नाम पदान्तर समभिव्याहाराभाव विशिष्ट क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपम् इत्युक्तत्वात् अत्र पदान्तर समभिव्याहार विशिष्ट क्रियान्तराकांक्षायाः उत्थिते सद्भावेपि न कापि हानिः इति सिद्धम्। एवं रीत्या अस्मिन् पाठ्यांशे सिद्धत्वं साध्यत्वं च परिष्कृतं यल्लक्षणं वर्तते तत् अत्र प्रदर्शितम्। एवं रीत्या अयं पाठ्यांशः अत्र समाप्तः।